नैपुण्यं वैमुख्यं परित्यागः मतान्तरपरिष्वङ्गः अस्थिरता सामरस्यम् इत्यादि भावाः त्रैगुण्यजालेन कल्पिताः भगवत्सङ्कल्पादिना। यदि कश्चन तत्र मध्वसम्प्रदाय अनुयायी भवेत् केषाञ्चन हरिपादाकार ऊर्ध्वमुद्राणां धरणं क्रियते, ध्रियकुण्डरं तत्र ध्रियते, न किमपि ध्रियते अन्येन, एते सर्वे तत्र खण्डनमण्डनं कुर्वाणः बहवः बहुविधाः जनाः सन्ति, म्लेच्छाः सन्ति, विविधाचारसम्पन्नाः सन्ति, सर्वं भगवत्सङ्कल्पं भगवदधीनमेव इति तत्र शास्त्रवर्यैः उक्तम्। एवं भगवता प्रमाणीकृतं गीताशास्त्रे न तु देवताभक्तिविषये मतानाम् अनुष्ठानविषये च सामान्यविषये आहारादिकं प्रारभ्य आहारो वा आहारादिकं शरीरस्य आहारादिकं प्रारभ्य आत्मनः आहारः आत्मसाक्षात्कारपर्यन्तं तत्सर्वं तेषां त्रैगुण्यजालेन भगवता भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया इति कथितं किल तद्वद्विति अत एव न बुद्धिभेदं जनयेत् इति कथितं। परन्तु ये ये तत्र जिज्ञासवस्सन्ति पिपटिषवः विविधषवस्सन्ति तादृशानां तद्वक्तव्यमेव। खण्डनं कुत्रचित् कर्तव्यं कुत्रचित् न कार्यम्। यदि तत्र अज्ञातारस्सन्ति ये तत्र अर्धपक्वाः अपक्वाः सन्ति तादृशानां विषये बोधनं वा खण्डनं वा न कार्यं। वयं तत्र खण्डिता भवेम, शिरःखण्डिता भवेम, अत एव परिपक्वानां विषये तु कार्यमेव। अत एव बहवः वादविवादखण्डनमण्डनात्मका ग्रन्थाः बहवः कृताः, शतदूषणी शतभूषणी, श्रीभाष्यं शिवार्कवणिदीपिका, वेदान्तकौस्तुभग्रन्थः इति बहवः ग्रन्थाः, आधुनिके अपि बहवः ग्रन्थाः। एवं विशिष्टाद्वैतविजयग्रन्थः सप्तविधानुपपत्तिपरीक्षा सप्तविधानुपपत्तिनिरूपणम् इति तत्र अद्वैतविशिष्टवैदीनां परस्परखण्डनमण्डनग्रन्थः। तत्र अधुना एव मन्ये विंशतिसंवत्सरेभ्यः प्राग् प्रकाशितोऽयं ग्रन्थः, सच्चासभापि सञ्जाता चनपुर्याम्। एवं शृङ्गेरी तत्र शङ्कराचार्यभक्तसभाद्वारा अद्वैतद्वैतमतस्य खण्डनग्रन्थः कश्चन विरचितः, श्रीमच्छङ्करभगवत्पादानाम् आर्जवं श्रीमदानन्दतीर्थानां साहसञ्च इति ग्रन्थः विरचितः, तत् प्रायशः पठित इति मन्ये। मयि तु बहवः ग्रन्थाः एतादृशाः। एवम् अद्वैतिनां मध्येपि मूलविद्यानिरासः विषये तु चर्चा सञ्जाता। एवं मण्डनमिश्रवाचस्पतिमिश्राणां काले समकालीनाः तेषां मतम्, एवं मधुसूदनसरस्वती इति भक्तिमतं तदनन्तरम् आगतम्। इति प्राक् शङ्कर सशङ्कर शङ्करानन्तर इति मतत्रिकं सम्प्रदायत्रिकं तत्र सञ्जातम् अद्वैतमतेपि। एवं वेदान्तिकदेशलोकदेशिक इति अष्टादशभेदाः सञ्जाताः। एवं निम्बार्ग वल्लभ स्वामिनारायण। परन्तु पुष्पाणां विविधानां वर्णसंयुक्तानां पुष्पाणाम् अनुभूतिः अस्माभिः सानन्दं क्रियते, तद्वत् ज्ञानस्य विकास एव न तु व्यक्तिदूषणविषये। तेषां ज्ञानगतिः यादृशी भवति भगवत्सङ्कल्पेन तेषाम् अनादिवासनया येन मार्गेण तत् प्रचलति तदनुसृत्य एव तेषां भावः साक्षात्कारः दृष्टिः इत्यादयः पतन्ति प्रवहन्ति च, तद्वारा तेषां बोधनं वा ग्रन्थलेखनं वा शास्त्रविस्तारं वा क्रियते। अत एव भगवत्सङ्कल्परूपेण तेषां त्रैगुण्यजालात्मकचेष्टारूपेण ज्ञानानां वैविध्यभावेन लोके बहुविधाः जनाः सन्ति, न एकेन मार्गेण सर्वे बद्धाः भवेयुः, न एकेन आहारेण सर्वे तृप्ताः भवेयुः, बहूनां जनानां रसनानुगुणम् आहारादिभेदकं विद्यते। यतः बहवः जनाः विद्यन्ते सोपानवत् तेषां क्रमशः ज्ञानं प्राप्य सम्प्राप्य तेषां तत्र उच्छगतिः अथवा श्रेष्ठा गतिः तत्र प्राप्तव्या। अत एव भगवता निर्मितोऽयं कार्यक्रमः यत् तेषां यथामति किञ्चित् ज्ञात्वा यथाशक्तिं कृत्वा च यथामति विज्ञाय यथाशक्ति तत्र अनुष्ठानादिकं कृत्वा क्रमशः ते ऊर्ध्वं गच्छेयुः इति भगवता सङ्कल्पितोऽयं कार्यक्रमः। अत एव बहवः खण्डनमण्डग्रन्थाः आसन्। अधुना तु न तु तत्त्वज्ञानेन परिपूरिताः तत्त्वज्ञानेन तृप्ताः तत्त्वज्ञानविविधशवः अतीव अङ्गुलिमेया एव दृश्यन्ते। अद्वैतं विद्यन्ते चेत् तेषाम् अद्वैतशब्देन आकृष्टाः, नो चेत् आचार्यैः आकृष्टाः, विशिष्टाद्वैतशब्दश्चेत् ते अपि आकृष्टाः एव।
तत्रापि साधनत्रिकं प्रतिपाद्यते आकर्षण एवं मितदृष्टिः नो चेत् परिमितदृष्टिः एवं परंपरा मम पितृवर्याः एवम् आसन् अतएव अहं तस्मिन् संप्रदाये अधुना तु प्रविष्टोऽस्मि इति परम्परागतमार्गः अनन्तरं तु द्वितीयः आकर्षणम् आकर्षणबलेन सर्वे इतस्ततः ब्रह्माणाः सन्ति बहवः अनन्तरं परिमितदृष्ट्या मया न चिन्तितं किमपि न चर्चितं न तु विवादवादादयः सञ्जाताः परन्तु मम परिमितदृष्ट्या एवम् अनुमीयते मया अहं तत्र अनुष्ठानं करोमि न किमपि तस्य परिवर्तनं सञ्जायते न कर्तुं शक्नोमि इति केषाञ्चन मतम् एवं केषाञ्चन परम्परागतानाम् एवम् आकृष्टानां जनानाम् एवं केषाञ्चन जनानां यदि तेषां परिमितदृष्टिः यावती विद्यते तदनुसृत्य ते तत्र गच्छन्तः सन्ति येषां विषये गुणत्रयं विद्यते ते एव वक्तव्याः ते एव श्रोतव्याः ते एव बोधितव्याः ते एव अङ्गीकार्या इति येषां तु तत्र इच्छा विद्यते अभिरुचिः विद्यते येषां ग्रहणसामर्थ्यं विद्यते येषां समर्पणभावो विद्यते तेषु अस्माकं सम्प्रदायस्य निर्धारणं वा तत्र संस्थापनं वा कर्तुं शक्यते इच्छा भवेत् इच्छानन्तरं तत् सामर्थ्यं भवेत् ग्रहणशक्तिर्भवेत् समर्पणभावो भवेत् परिवर्तनमिति कन्वर्षन् इति अधुना अभिधीयते किल तत्र केषाञ्चन सम्प्रदायानाम् अभिप्रायः न साङ्कर्यं कार्यमिति यदि तत्र नूतनप्रविष्टानां कृते तत्र प्रतिबन्धकात्मकदृष्टिः क्रियते ज्वरास्त्रसम्प्रदायो विद्यते किल तत्र कोऽपि न तत्र प्रविष्टो भवेत् तेषां किञ्चित् तेषाम् अभिप्रायः यः कोऽपि अन्यः आगच्छेत् चेत् अस्माकम् आचार्यस्य साङ्कर्यं भविष्यति अनन्तरमपि समाजे तत्र समरोऽपि भवेत् यदि तत्र द्वैतसम्प्रदाये वा विशिष्टाद्वैतसम्प्रदाये वा कश्चन तुरुष्कस्य यदि पञ्चसंस्कारादयः कृत्वा क्रियते चेत् महान् कलहः सञ्जायते समाजे अत एव धीरा एव कर्तुं शक्नोति स्पिरिचुवल् करेज् इति उच्यते किल आध्यात्मिके स्थैर्यं धैर्यं च येषु वर्तते तादृशाः शक्तिसम्पन्नाः न केवलं ज्ञानसम्पन्नाः ते एव अन्येषां परिवर्तनं अन्येषां परिवर्तनं मार्गदर्शनं समाजे ते एव कर्तुं शक्नुवन्ति यदि अन्यपुरुषाः एव कुर्वन्ति चेत् ते सर्वे शिरोहीना भवेयुः झटिति अत एव ये तादृशाः सन्ति तादृशानामेव बोधनं कार्यम् अनन्तरं संस्कृति संस्कृत चरित्र ऐतिहासिक दृढीकरण एवं खण्डन इति वाक्यार्थसभायाः प्रयोजनं षड् विद्यते एतादृशेषु सभामण्डपेषु एव संस्कृतं संस्कृतध्वनिः श्रूयते इति एतैः कथितं ये तत्र संस्कृते वक्तारः सन्ति तादृशानामपि यदि मनसि वा आदर्शं दृष्ट्वा वा स्वच्छायां दृष्ट्वा एव वक्तुं ते प्रयतमानाः बहवः सन्ति अभ्यासाय वा भाषायाः वर्धनाय वा भाषायाः शोभायाः अधिवर्धनाय वा तैः साकं तत्र व्यवहर्तुमपि जनाः न सिद्धाः सन्ति संस्कृते ये पठन्तः सन्ति तादृशानामेव एवं विद्यते आङ्ग्लभाषायां वा संस्कृतभाषायां वा विलिखन्तु इति अत एव मया कथितं कस्मिंश्चित् सम्मेलने भाषा अनुवादमाध्यमेनैव संस्कृतस्य तत्र विनष्टं सञ्जातं संस्कृतभाषा तु विनष्टा समभवत् अनुवादभागेन किञ्चित् गीता पठितव्यं चेत् गीता पठितव्या गीताज्ञानं सम्पादितव्यं चेत् तत् सर्वत्र सर्वासु भाषासु लभ्यते किल आङ्ग्लभाषायां पठेम नो चेत् आन्ध्रभाषायां पठेम इति तत्र अलक्ष्यभावेन एव संस्कृतस्य अलक्ष्यीकरणं निर्लक्ष्यीकरणं सञ्जातम् अत एव अनुवादेन यदि केचन जनाः संस्कृतभाषायाः माहात्म्यं विज्ञाय समग्रवास्तविकरसं तत्र स्वीकर्तुकामाः संस्कृतभाषायामेव अस्माभिः भाष्यादयः पठितव्याः इति न कोऽपि तत्र प्रवर्तेत बहवज्जनाः ते सर्वे यदि अन्यासु भाषासु उपलभ्यन्ते किल किमर्थं संस्कृतं पठेम इति संस्कृतविषये सर्वे संस्कृतं दूरीकृतवन्तः अत एव संस्कृतभाषायाः प्रचारः विद्वत्सभाद्वारा वाक्यार्थसभाद्वारा सञ्जायते अनन्तरम् अस्माकं संस्कृतिः कथम् आसीत् एतैः कथितं प्रतिगृहे सर्वे विद्यमानाः सामान्यजनाः अपि उत्कृष्टं विषयमेव विचिन्त्यमानाः तत्त्वार्थविचिन्तनतत्पराः
तत्र ते आसन् इति एते कथितवन्तः अस्माकं संस्कृतिः कथम् आसीत्